अभिवादये अहमस्मि नारायण दत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। सर्वादौ दीपावल्याः शुभकामनाभिः सह प्रस्तूयमानाः सन्ति अद्यतन्यः प्रमुखाः वार्ताः। दीपमालाभिः देदीप्यमानमस्ति भारतम्। सश्रद्धं सोल्लासं च समाचर्यमाणमस्ति दीपावलीपर्व। देशस्य सीमवर्ती क्षेत्रस्थेषु वीरसैनिकेषु अपि दीपावल्याः हर्षः। प्रधानमन्त्रिणा तावत् सन्दिष्टं दीपावल्याः विलसन्तु शुभाः कामनाः सर्वेभ्यः। अयोध्यानगर्यां नवमः दीपोत्सवः सिद्धः। सर्वतः भव्यः। ध्वस्ताः भूताः गताः अनेक कीर्तिमानस्तम्भाः। गिनीज़ वर्ल्ड रिकॉर्ड्स इत्येतस्य कीर्तिद्वयम् अभिनवम् अपि जातं सृष्टम्। बिहार विधानसभा निर्वाचनम् अभिलक्ष्य द्वितीयचरणपरस्य नामाङ्कनप्रपूरणस्य अथ द्वितीयचरणपरस्य नामाङ्कनप्रत्यावर्तनस्य अपि अद्य अन्तिमः दिवसः। कांग्रेस दलेन तावत् स्वीय 6 प्रत्याशिनां नामानि सूचितानि। भगवतः बुद्धस्य पवित्रावशेषाः रशिया देशात् पुनरपि भारतं प्रत्यावर्तिताः। जम्मू कश्मीर प्रदेशस्य उपराज्यपालेन उद्घुष्टम् एतेन भारत रशिया देशयोः सम्बन्धाः इतोपि भवेयुः दृढाः मधुराः च। अथ इस्रायेलदेशेन विहितं गाजा क्षेत्रे पुनरपि प्रबलम् आक्रमणम्। एतदाक्रमणकारणात् 18 जनानां मृत्युः। नेतन्याहू इत्येतेन स्वीया सेना गाजा क्षेत्रे काठोर्येण व्यवहर्तुं विनिर्दिष्टम्। गते एव मासे वस्तुतः इस्रायेल हमास इत्येतयोः मध्ये संघर्षविरामस्य जाता आसीत् घोषणा। साम्प्रतं वार्ताः विस्तृतीकृताः। दीपमालाभिः सम्पूर्णमपि भारतं देदीप्यमानमालक्ष्यते। सश्रद्धं सोल्लासं च वस्तुतः एतत् पर्व सकले अपि देशे समाचर्यमाणमस्ति। देशस्य सीमवर्ती क्षेत्रस्थेषु वीरसैनिकेषु अपि दीपावल्याः हर्षप्रकर्षः दृष्टिपथम् आयाति। तावत् प्रधानमन्त्रिणा मोदिना अपि दीपावलीमालक्ष्य सामाजिकसञ्चारपटले एक्स इत्यत्र दीपावल्याः शुभकामना सन्देशः प्रदत्तः। भव्यं दिव्यम् अलौकिकं च इत्येवं भूतमेव अयोध्यायाः अभिज्ञानं। रामनगरी पुनरपि नवम् इतिहासं सृष्टवती। वस्तुतः तत्र सरयू तटम् आरभ्य श्रीराममन्दिरं यावत् प्रतिदिशम् एव अभिरामः प्रकाशः दृष्टिपथम् आयातः। 26 लक्षाधिकाः दीपाः अयोध्यां समग्रां दीपितवन्तः। मुख्यमंत्री योगी आदित्यनाथः अपि भव्यं दीपोत्सवस्थलं सम्प्राप्य उक्तवान् यद् अयोध्या अधुना केवलं नगरी एव न प्रत्युत सनातनसंस्कृतेः आत्मभूता अपि इति। ये दीप केवल दीप नहीं है, यह दीप 500 वर्षों के अंधकार पर आस्था के विजय के प्रतीक भी हैं। 500 वर्षों में किस प्रकार के अपमान को झेलना पड़ा था और किस प्रकार के संघर्षों से हमारे पूर्वज जूझे थे, ये दीप उसी के प्रतीक स्वरूप हैं। और तब मर्यादा पुरुषोत्तम भगवान श्री राम तंबू में विराजमान थे और अब जब दीपोत्सव का 9वां संस्करण हो रहा है तब भगवान राम अपने भव्य और दिव्य मंदिर में विराजमान हैं। तावत् दीपावली पर्व अभिलक्ष्य समाजवादी पार्टी इत्येतस्य दलस्य प्रमुखस्य अखिलेश यादवस्य प्रतिकूलं वक्तव्यं समक्षमायातं। यस्मात् कारणात् राजनीतिपरं वातावरणं परस्परं प्रातिकूल्यम् अनुभूयमानमस्ति। वस्तुतः अखिलेश यादवेन दीपाः अथ सिक्थवर्तिकाः धनस्य
अपव्ययकारकत्वेन निरूपिताः। तेन अग्रे उक्तं यदस्माभिः क्रिस्मस् इत्येतस्मात् पर्वणः अवबोधः विधेयः। अनुक्रमम् असौ अयोध्यानगर्यां योगीप्रशासनपक्षतः प्रत्येकवर्षे आयोज्यमानं भव्यं दीपोत्सवमभिलक्ष्य अपि प्रश्नचिह्नं समुत्थापितवान्। तावत् अखिलेश यादवस्य एवम् अनर्गलं वक्तव्यं विरुध्य प्रत्युत्तरं भाजपा इत्येतस्य दलस्य नेता अमित मालवीयः प्रदत्तवान्। प्रत्युत्तरे एक्स इत्याख्ये सामाजिकसञ्चारपटले असौ लिखितवान् यदस्माकं पर्वाणि प्रति अखिलेश यादवस्य संवेदनहीनता समक्षम् आयाति इति। अमित मालवीयः वस्तुतः सामाजिकान्तर्जालपटले इतोपि लिखितवान् यत् दीपावलीरूपं शुभपर्व अस्माकं सांस्कृतिकाध्यात्मिकमूल्यानां प्रतीकभूतमस्ति। एतद् न केवलं प्रकाशस्य पर्व अस्ति, प्रत्युत अन्धकारं विरुध्य प्रकाशविजयस्य सन्देशमपि प्रयच्छति। अथ दीपमालाः सिक्थवर्तिकाः च अस्माकं सनातनपरम्परायाः प्रतीकभूताः, याः प्रतिगृहसम्बद्धया भावनया श्रद्धया च संयुक्ताः भवन्ति। असौ अग्रे अलिखत् यत् अखिलेश यादवः तावत् भारतस्य परम्परा वैविध्यस्य सम्मानं कुर्यात्। एषा एव न्यायपरायणपरा धर्मनिरपेक्षता अस्ति इति। उत्तराखण्डस्य राजधान्यां प्रथमः धन्वन्तरि महोत्सवः आयोजितं गतः। तावत् राज्यस्य मुख्यमन्त्री पुष्कर सिंह धामी इत्यसौ आभासीय माध्यमेन उपस्थितेभ्यः जनेभ्यः प्रथम धन्वन्तरि महोत्सवस्य शुभकामनाः प्रदत्तवान्। मुख्यमंत्री माणाग्राम स्थितस्य हर्बल वर्ल्ड हिमालये धन्वन्तरि धाम्नः प्रशंसां कुर्वन् उक्तवान् यत् एतद् धाम आयुर्वेद प्राकृतिक चिकित्सायाः समग्र विश्वस्य एकमेव समग्रं केन्द्रम् अथ भारतस्य आरोग्य संस्कृतेः जीवत्स्वरूपम् इति। सर्वप्रथम आज के इस पावन अवसर पर आप सभी को प्रथम धन्वंतरि महोत्सव की बहुत बधाई देता हूं, शुभकामनाएं देता हूं। मुझे जानकर अत्यंत प्रसन्नता हो रही है कि यमकेश्वर के माला ग्राम में स्थापित हर्बल वर्ल्ड हिमालय श्री धन्वंतरि धाम आयुर्वेद और प्राकृतिक चिकित्सा का पूरे विश्व का एकमात्र समग्र केंद्र है। ये धाम भारत की आरोग्य संस्कृति का जीवन स्वरूप होगा। मुझे पूरा विश्वास है कि ये पवित्र स्थल न केवल आयुर्वेद, योग, औषधि, वनस्पतियों और समग्र स्वास्थ्य के क्षेत्र के लिए अत्यंत उपयोगी साबित होगा, बल्कि प्राकृतिक चिकित्सा के क्षेत्र में नवाचार, अनुसंधान और प्रशिक्षण को बढ़ावा देने में भी महत्वपूर्ण भूमिका निभाएगा। बिहार विधानसभा निर्वाचनस्य प्रथमचरणान्तर्गतम् 18 जनपदानां 1,विंशत्यधिकैकशत संख्याकेभ्यः आसनेभ्यः नाम प्रत्यावर्तनस्य अद्य अन्तिमं दिनमस्ति। विभिन्नैः राजनीतिकदलैः अथ निर्दलीय प्रत्याशिभिः प्रपूरितेषु 96,400 संख्याकेषु नामाङ्कनपत्रेषु 87,400 संख्याकानि नामाङ्कनपत्राणि निरस्तीकृतानि सन्ति। अत्रावधौ द्वितीयचरणस्य नामाङ्कनप्रपूरणप्रक्रियायाः अपि अद्य अन्तिमं दिनम् अस्ति। भगवतः बुद्धस्य पवित्रावशेषान् भारतं प्रत्यानेतुं रशिया देशं सम्प्राप्तः जम्मूकश्मीरराज्यस्य उपराज्यपालः मनोज सिन्हा इत्यसौ रशिया देशस्य कल्मीकिया प्रान्तस्य स्वकीयं समकक्षं सम्मिलितवान्। तावत् मनोज सिन्हा इत्येतस्य कल्मीकिया प्रान्तीय राज्यपालस्य बातू खाक्शो इत्येतस्य च मध्ये उच्चस्तरीया वार्ता सञ्जाता। एतस्यां वार्तायाम् उभाभ्यां भारत-रशिया-देशयोः सम्बन्धम् इतोपि दृढतरं विधातुं चर्चा साधिता। अत्र क्रमे जम्मूकश्मीरप्रदेशस्य उपराज्यपालः मनोज सिन्हा इत्यसौ अभिव्यक्तवान् यत् भगवतः बुद्धस्य आदर्शाः आधुनिकेभ्यः युवजनेभ्यः अत्यन्तं प्रासंगिकाः सन्ति इति। अभी आपके सम्मुख ही कल्मीकिया की राजधानी एलिस्टा से भगवान बुद्ध के पवित्र अवशेष लेकर के हम लोग आए। ये सच है कि यात्रा बड़ी संक्षिप्त थी, लेकिन जिस तरह की आस्था, जिस तरह की श्रद्धा भगवान बुद्ध और उनके अवशेष में, उनकी शिक्षा में कल्मीकिया के नागरिकों में है, वो अद्भुत है, अविस्मरणीय है। भारतेन चिकित्साक्षेत्रे महती उपलब्धिः समधिगता अस्ति। भारतेन वस्तुतः स्वकीयः प्रथमः स्वदेशस्तरीयः एंटीबायोटिक नेपिथ्रोमाइसिन इत्येषः औषधिविशेषः विकसितः अस्ति, यः श्वसनसम्बद्धानां संक्रमणानाम् उपचारे प्रभावशाली सिद्ध्यति। येषु सामान्यतः एंटीबायोटिक इत्येतत् प्रकृतिकाः औषधयः प्रभावं न जनयन्ति।
वस्तुतः एंटीबायोटिक नेपिथ्रोमाइसिन इत्येषः औषधिविशेषः विशेषतः कर्करोगेण अथ मधुमेहरोगेण पीडितानां रोगिणां कृते अत्यन्तम् उपयोगी भवितुमर्हति। तावत् भारतप्रशासनस्य जैवप्रौद्योगिकी विभागेन अथ च प्रशासनेतरेण औषधनिर्माणपरेण वॉकहार्ट इत्येतेन समवायेन सम्मिल्य एतस्य औषधिविशेषस्य निर्माणं विहितमस्ति। केन्द्रीयमन्त्री डॉ जितेन्द्र सिंहः एतस्याः समर्जितायाः उपलब्धेः प्रशंसाम् अकरोत्। अवदत् च यत् भारतेन अनुसन्धान नवाचारयोः क्षेत्रे वैश्विकमान्यताम् अधिगन्तुम् आत्मनिर्भर नवाचार पारिस्थितिकी तन्त्रस्य निर्माणं करणीयम् इति। एतेन साकमेव असौ स्वदेशे निर्मितः एंटीबायोटिक नेपिथ्रोमाइसिन इत्येषः औषधिविशेषः आत्मनिर्भरता दिशि महत्त्वपूर्णा उपलब्धिः इति ख्यापितवान्। अद्यैव दीपावलीपर्व अस्ति। यद्यपि श्वः सायं यावत् अमावस्यातिथिः तथापि अद्य सम्पूर्णरात्रिं यावदेव अमावस्यातिथित्वात् दीपावल्यनुष्ठानं सर्वथा समुचितम्। वस्तुतः सनातनधर्मसम्बद्धानि पर्वाणि अवलम्ब्य नाम तेषाम् आचरणदिवसविशेषमालक्ष्य विशेषतः एषु दिवसेषु बहुशः विवादः जायते। एकमेव पर्व प्रायशः दिनद्वये आचरितुं विद्वद्वर्गे कलकलः अपि बहुधा भवति। एतस्मिन् सन्दर्भे तु मूर्धन्याः ज्योतिषशास्त्रविशारदाः एव प्रामाण्यं भजन्ते। तावत् पर्वाणि मुहूर्तादिकं च अभिलक्ष्य सम्पूर्णानन्द संस्कृत विश्वविद्यालयस्य ज्योतिर्विद् डॉ मधुसूदन मिश्रः विशिष्य देशस्य नाम स्थानस्य माहात्म्यपुरस्सरं सर्वं ज्ञापितवान्। शास्त्रेषु देशः यस्मिन् अर्थे नियुक्तः स देशस्तु भारतदेशः न। देशः यस्मिन् स्थाने वयं निवसामः स देशः इति। भवति किं यदि द्वयोः स्थानयोः सूर्योदयः भिन्नः भिन्नः सूर्यास्तकालः भिन्नः भिन्नः तर्हि ये यानि कर्माणि ये च पर्वाः यानि च पर्वाणि वा अस्माकं सूर्योदयाश्रितानि सन्ति तर्हि तेषां तु निर्णये व्यत्यासः भविष्यत्येव। यतोहि सूर्यास्तसमये या तिथिः भवेत् तां तिथिम् आश्रित्य यत् कर्म कर्तव्यं सा तिथिः यदि सूर्यास्तात् प्राक् अतः इदं तु स्थानवैलक्षण्यं भारतस्य यः परिधिः तस्य परिधेः यद्विस्तारमानं तत्र इदं वैलक्षण्यम्। एकस्मिन् भारते यदि स्थानद्वये दिनद्वये पर्व भवति चेत् अत्र विसङ्गतिः नास्ति। इदं गणितस्य सौकर्यं। चिन्तयन्तु यदि एकस्मिन्नेव समये सम्पूर्णे भारते दीपावली भवेत् तर्हि आधुनिकाः वैज्ञानिकाः इदमपि तर्कं कुर्वन्ति तेषाम् इममपि तर्कम् अस्ति सम्पूर्णे भारते कथम् एकवारमेव तद् भवेत्। द्विधा क्रियते चेत् पुनः तर्कायते पुनः द्विधा कथम् अस्ति। वस्तुतः इदं वैलक्षण्यं। यस्मिन् समये सूर्यग्रहणं जम्मूप्रान्ते दृश्यते तस्मिन् समये कर्णाटके न दृश्यते। दृश्यपदार्थे यथा भेदः वर्तते तथैव व्रतपर्वणि अपि सूर्योदय सूर्यासम्बन्धिनी या स्थितिः सा स्थितिः भिन्ना भिन्ना भविष्यत्येव। ज्योतिषशास्त्रस्य अयम् अधिकारः अस्ति इयं तिथिः एतावत् पर्यन्तं भविष्यति। पुनः सा तिथिः पर्वव्यापिनी अस्ति नास्ति वा अयं तु विषयः धर्मशास्त्रीयः। अतः अस्माभिः उभयोर्विषयोः पार्थक्यम् अवगन्तव्यम्। इदानीं समस्या का अस्ति ये पञ्चाङ्गकर्तारः सन्ति ते धर्मशास्त्रम् अबुद्ध्वैव निर्णयं कुर्वन्ति कथञ्चित्। ये धर्मशास्त्रविदः सन्ति ते पञ्चाङ्गनिर्माणे दक्षाः न सन्ति। अतः अन्येषु देशेषु यथा पञ्चाङ्गसुधारसमितयः सन्ति राष्ट्रीयपर्वनिर्माणसमितयः सन्ति नेपाले वर्तते भारतेपि वर्तते। पुरा मेघनाथ साहा महोदयानाम् अध्यक्षे दीनानाथ चुलेट् पञ्चाङ्ग समितिः आसीत्। तया समित्या भारते सर्वाणि पर्वाणि एकदिने एव भवेयुः तदर्थम् एकः यत्नः विहितः। तादृश्यः समितयः इदानीम् अपेक्ष्यन्ते। अतः पञ्चाङ्गकर्तारः शुद्धाः एव। स्थानभेदेन यद् वैलक्षण्यं तद् वैलक्षण्ये अस्माभिः तस्य समाधानं संशोधनं कर्तव्यं। केचन तेषु पञ्चाङ्गकार्येषु अपि केचन त्रुटिपूर्णाः स्युः न वा स्युः। गणिते तु त्रुटिः भवितुमर्हति परन्तु सिद्धान्ते कथमपि विसङ्गतिः नास्ति। तावत् इस्रायेलदेशेन गाज़ाक्षेत्रे पुनरपि प्रबलम् आक्रमणं विहितमस्ति। एतदाक्रमणकारणात् तत्र 18 जनानां मृत्युः अपि सूच्यते। नेतन्याहु इत्येतेन स्वीया सेना गाज़ाक्षेत्रे काठोर्येण व्यवहर्तुं विनिर्दिष्टा अस्ति। गतेव मासे वस्तुतः इस्रायेल् हमास् इत्येतयोः मध्ये सङ्घर्षविरामस्य घोषणा जाता आसीत् परमेतन्मध्ये पुनरपि आक्रमणस्य वृत्तम् एतदागतम्। एतद्धि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।